स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं भजामि शरणं हरे सर्वेश्वरमकारेषु त्रयस्ते भुवनेश्वर देवादिसन्तु न सिद्धे ब्रह्मेशा न जनार्दन विश्वेशं माधवं दुण्डीं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गा भवानीं मणिकर्णिका बिन्दां बिन्देश्वरीं कालीं गङ्गां षष्ठभुजां तथा रामेश्वरं च बिन्देशं भैरवं प्रणमाम्यहं त्रिवेणीं माधवं सोमं भरद्वाजं च वासुकीं वन्दे अक्षयवनं शेषं प्रयागं तीर्थनायकम् अयोध्या मथुरा माया काशी काञ्ची अवन्तिका पुरी द्वारमतिश्चैव सप्तेता मोक्षदायकः विनायकं गुरुं